भूतानि समारय्य कियन्तो देवनायकाः कल्पवृक्ष प्रसूर्णस्थानि सर्वंस्तत्र समाकिरणसुत उवाच एवं तेष्वकचित्तेषु श्रीमद्भागवतस्य च महात्म्यमुच्यते स्पष्टं नारदाय महात्मने कुमार ऊचुः वदते पठति स्माभिर्महिमा सुखशास्त्रज यश्रवणमात्रेण मुक्तिकरतले स्थिता सदाशिव्य श्रीमद्भागवती कथा यश्रवणमात्रेण हरिश्चित्तं समाश्रयत ग्रन्थोऽष्टादश सहस्रोद्वादश स्कन्धसंहितः परीक्षित सुख संवाद शृणु भागवतं सततः तावद संसार चक्रेस्मिन् भ्रमते ज्ञानतापमान् यावद् कर्णगता नास्ति सुखशास्त्र कथाक्षणा किं श्रुतिर्भवति शास्त्रे पुराणस्य भ्रमावहि एकं भागवतं शास्त्रम् अत्यदानेन गर्जति कथा भागवतस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं विभसतां पापनाशनम् अश्वमेधसहस्राणि भजते यशतानि च सुखशास्त्रकथा यस्य कलं नार्हन्ति षोडशे या तावत् पापानि देहेऽस्मिन् वसन्ति तबोधनाः यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरेः न गङ्गा न गया काशी पुष्करं न प्रयागगं सुखशास्त्रकथा यस्य फलेन समदं नयेत श्लोकार्धं श्लोकपादं वा नित्यं भागवतोद्भवं पठस्व सम्मुखे नैव यदि शस्य परां गतेम् वेदाधिन वेदमाता च पौरुषं सुक्तमेव च त्रयी भागवतं चैव द्वादशाक्षरैव च द्वादशात्मप्रयागस्य कालसंवत्सरात्मकः ब्रह्माणस्ताग्निहोत्रं च सुरभिर्द्वादशी तथा तुलसी स बसन्तस्य पुरुषोत्तमैव च एतेषां तत्त्वतः प्राज्ञेन पृथग् भामयिष्यते यस्य भागवतं शास्त्रं वाचयेदर्थतोर्निशं जन्मकोटिकृतं पापं नश्यति नात्र संशयः श्लोकार्धं श्लोकपादं वा पठेद् भागवतं जयः नित्यं पुण्यमवाप्नोति राजसूयाश्वमेधयोः उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैव धेनूनां सेवनं समम् अन्तकालदेनैव श्रूयते सुखशास्त्रवान् प्रत्यातस्यैव वैकुण्ठं गोविन्दोऽपि प्रयच्छति एम सिंहयुतं चैतद्वैष्णवाय ददाति जः कृशेन सहसायुजं सपुमान् लभते ध्रुवम् आजन्ममात्रमपि येन सठेन किञ्चित् चित्तं विदाय सुखशास्त्रकथानपिता चन्दारवत्सखरवदवत् तेन नीतं मिथ्या स्वजन्मजननी जनिदुःखभागा निगदित सत्पापकर्म येन श्रुतं सुखकथा वचनं न किञ्चित् दिक्तं नरं पशुसमं भूभाररूप एवं वदन्ति दिवि देवस्य